वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दं स्वागतं व्याहरामः। अस्मन्नामधेयं जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्यः अस्मि। सम्प्रति नागेशोपाध्यायप्रणीत वैयाकरणसिद्धान्तलघुमञ्जूषाम् आश्रित्य यत् पंचदशं पत्रं वर्तते तत्र पराजेरसोढः इति सूत्रार्थविचारः अद्य क्रियते। अस्य पाठस्य मुख्याः अंशाः भवन्ति यथा प्रस्तावना, उपोद्घातः, पराजेरसोढः इति सूत्रस्य लघु व्याख्यानं, वैयाकरणसिद्धान्तलघुमञ्जूषारीत्या एतत् सूत्रार्थविचारः, खण्डदेव नागेशोपाध्याययोः प्रकृतसूत्रार्थविषये समानं मतं, सूत्रप्रत्याख्यानप्रकारः, जगदीशमतनिरूपणं, तत्र नागेशोपाध्यायस्य आशयः, ततः पाठस्य सारः इत्येते अंशाः अद्यतनपाठे मुख्याः भवन्ति। अत्र प्रस्तावनारूपेण किञ्चिदुच्यते। अतीते पाठे अपादानसंज्ञाविधायकेषु सूत्रेषु द्वितीयं सूत्रं भीत्रार्थानां भयहेतुः इति तत्सूत्रार्थः विचारितः। तदवसरे तस्य सूत्रस्य लघु व्याख्यानं, नागेशोपाध्यायरीत्या सूत्रार्थविचारः, ततः गदाधरभट्टरीत्या सूत्रार्थनिरूपणं, तस्य मतस्य निराकरणम्, एवं भीत्रार्थानां भयहेतुः इति सूत्रस्य प्रत्याख्यानप्रकारः इत्येवमाद्याः अंशाः विस्तरेण विचारिताः। सम्प्रति अस्मिन् पाठे अपादानसंज्ञाविधायकेषु सूत्रेषु तृतीयं सूत्रं विचार्यते। पराजेरसोढ इति सूत्रं विचार्यते। पराजेरसोढः इति प्रकृतसूत्रस्य लघुव्याख्यानं, वैयाकरणसिद्धान्तमञ्जूषारीत्या सूत्रार्थविचारः, प्र उपसर्गपूर्वक जि धातोः अर्थद्वये प्रयोगः, खण्डदेव नागेशभट्टयोः ऐकमत्यं, जगदीशमतनिराकरणं, सूत्रप्रत्याख्यानप्रकारः, अन्ते पाठस्य सारः इत्येते अंशाः अत्र पाठे विचार्यन्ते इति उपोद्घातरूपेण एते अंशाः प्रस्तुताः। सम्प्रति पराजेरसोढः इति प्रकृतसूत्रस्य लघुव्याख्यानं क्रियते। अष्टाध्याय्यां प्रथमाध्यायस्य चतुर्थे पादे षड्विंशतितममिदं सूत्रं पराजेरसोढः इति। पराजेः असोढः इति पदविभागः द्विपदं सूत्रमिदम्। अत्र कारके इति सूत्रमधिक्रियते, तथा ध्रुवमपाये अपादानम् इति सूत्रात् अपादानम् इति पदमनुवर्तते। पराजेः इत्यत्र परापूर्वकः जिः पराजिः तस्य पराजेः इति मध्यमपदलोपि समासः। यथा देवपूजकः ब्राह्मणः देवब्राह्मणः इत्युच्यते, तद्वत् एवमेव शाकप्रियः पार्थिवः शाकपार्थिवः इत्युच्यते मध्यमपदलोपि समासे, तद्वत् प्रकृतेपि अत्र मध्यमपदलोपि समासः। अत्र असोढः इति पदं वर्तते। शः मर्षणे इति धातुः
तस्माद् धातोः निष्ठा इति सूत्रेण क्तप् प्रत्ययः क्रियते। तत्र ककारस्य अनुबन्धलोपे शः त इत्यवस्थायां होढः इति सूत्रेण धातुघटकस्य हकारस्य स्थाने ढकारः आदेशत्वेन विधीयते। षढ त इति स्थिते झषस्ततोर्धोधः इति सूत्रेण तकारस्य स्थाने धकारादेशे षढ ध तदनन्तरं ष्टुना ष्टुः इति सूत्रेण धकारस्य स्थाने ष्टुत्वेन ढकारे कृते षढ ढ इति वर्तते। इदानीं ढोढे लोपः इति सूत्रेण षढ इत्यत्र विद्यमानस्य ढकारस्य लोपः क्रियते। ष ढ इत्यवस्थायां वस्तुतः ढलोपे पूर्वस्य दीर्घोणः इति सूत्रेण अकारस्य दीर्घः प्राप्तः। यथा पुना रमते, हरि रम्यः, शम्भू राजते इत्यत्र यथा दीर्घः तद्वत् अत्रापि शकारोत्तरवर्तिनः अकारस्य दीर्घः प्राप्तः। किन्तु सहि वहोरोदवर्णस्य इति सूत्रेण अकारस्य स्थाने ओकारादेशः क्रियते। अनया रीत्या सोढ सोढ। अत्र वस्तुतः पूर्वं धात्वादेशः सः इति सूत्रेण षत्वं प्रवर्तते इति वक्तव्यमासीत्, विस्मृतम्। इदानीं तदुच्यते अनया रीत्या सोढः इति रूपं सिद्धम्। न सोढः असोढः इत्येवं नै इति सूत्रेण नै तत्पुरुषसमासः क्रियते। अनया रीत्या असोढः इति पदं निष्पन्नम्। इदानीं सूत्रार्थः एवं भवति, परापूर्वकजेः प्रयोगे, नाम परा इत्युपसर्गपूर्वकः यः जि अभिभवे इति धातुः तस्य धातोः प्रयोगे असोढः नाम सोढुम् अशक्यः अर्थः अपादानं स्यात् इति सूत्रार्थः लभ्यते। उदाहरणं भवति अध्ययनात् पराजयते। अस्मिन् उदाहरणे अनेन सूत्रेण अध्ययनस्य अपादानसंज्ञा तेन अपादाने पंचमी इति सूत्रेण पंचमी विभक्तिः प्रवर्तते। एवं स्थिते पराजयते इत्यत्र आत्मनेपदं श्रूयते। वस्तुतः जि अभिभवे इति धातुः परस्मैपदी, यथा जयति जयतः जयन्ति इति। किन्तु विपराभ्यां जेः वि इत्युपसर्गपूर्वकात् जिधातोः एवं परा इत्युपसर्गपूर्वकात् च जिधातोः आत्मनेपदं भवति इत्युक्तत्वात् अत्र पराजयते इति आत्मनेपदं सिद्ध्यति। एवं स्थिते अस्मिन् उदाहरणे प्र इत्युपसर्गपूर्वकः यः जि धातुः वर्तते तस्य अर्थः भवति न्यूनीभावः इति। एतावता अध्ययनात् पराजयते इत्युक्ते अध्येतुं ह्रसति नाम ग्लायति इति अर्थः भवति। नाम अध्ययनम् इत्युक्ते तस्य ग्लानिः, ग्लै हर्षक्षय नाम अत्यन्तं दुःखमायाति। इदम् उदाहरणं तमर्थं सूचयति। अनया रीत्या अकर्मकः अयं धातुः अस्मिन् उदाहरणे न्यूनीभावेन नाम ग्लान्या अध्ययनात् निवर्तते इति अर्थः सिद्ध्यति। असोढः इत्यत्र क्तप्रत्ययः पूर्वं कृतः। वस्तुतः क्तप्रत्ययः भूते अर्थे प्रवर्तते, किन्तु प्रकृते तु भूतकालस्य अविवक्षया भविष्यत्कालेपि इदं सूत्रं प्रवर्तते। तथा च
అధ్యయనాత్ పరాజేష్యతే ఇత్యత్రాపి ఇదం సూత్రం ప్రవర్తతే. ఏతావత్ అసోఢః ఇత్యత్ర యః క్తప్రత్యయః శ్రూయతే తస్య క్తప్రత్యయస్య యః భూతకాలః అర్థః తస్య భూతకాలస్య అవివక్షయా భావిని కాలేపి అపాదాన సంజ్ఞా ప్రవర్తతే ఇత్యర్థః. అసోఢః ఇతి కథనేన అసహ్యే అర్థే ఇదం సూత్రం ప్రవర్తతే ఇత్యర్థः వర్ణితः. తేన సహ్యే అర్థే తు న అపాదానత తదానీం సకర్మకః అయం ధాతుః భవతి. యదా సకర్మకః ధాతుః భవతి కర్మణి ద్వితీయా ఇది సూత్రేణ ద్వితీయా భక్తిః ప్రవర్తతే. యథా శత్రూన్ పరాజయతే. ఉభయత్రాపి కించిత్ భేదం పశ్యామः. అధ్యయనాత్ పరాజయతే ఇత్యత్రాపి పరాపూర్వకः జిధాతుః. శత్రూన్ పరాజయతే ఇత్యత్రాపి పరాపూర్వక జిధాతురేవ. కింటు అధ్యయనాత్ పరాజయతే ఇత్యత్ర పరా ఉపసర్గపూర్వకः జిధాతుః అకర్మకः తేన కర్మసంజ్ఞా నాస్తి. అతః అధ్యయనస్య అపాదాన సంజ్ఞా ప్రవర్తతే. ఏవం స్థితే యదా తు శత్రూన్ పరాజయతే ఇది ఉదాహరణం స్వీకుర్మః తదానీం తు అయం పరా ఉపసర్గపూర్వక జిధాతుః సకర్మకः అస్తి ఇది హేతోః అత్ర అపాదానత్వం న ప్రవర్తతే కింటు కర్మసంజ్ఞా ప్రవర్తతే. తేన కర్మణి ద్వితీయా ఇది ద్వితీయా భక్తౌ శత్రూన్ పరాజయతే ఇది సిద్ధ్యతి. సంప్రతి వైయాకరణ సిద్ధాంత రఘుమంజూషాకారాः ఏతత్ సూత్రార్థ విచారే కథం అభిప్రయంతి ఇది కించిదేవ పరిశీలయామः. తేషాం మహానుభావానాం పంక్తయః ఏవం సంతి ప్రకృతసూత్ర వ్యాఖ్యా అవసరే. అధ్యయనాత్ పరాజయతే కృత్యసాధ్యత్వధీ సమానాధికరణః తద్విషయక ఉత్సాహాభావః ధాతోరర్థః విషయోత్రాపాదానం పరాజయరసోఢ ఇతి సూత్రాత్. అధ్యయనాపాదానకః దేవదత్తకర్తృకः ఉత్సాహాభావः ఇతి బోధః తత్పూర్వికా నివృత్తిరితి వా. శత్రూన్ పరాజయతే ఇత్యత్ర తిరస్కారానుకూలో వ్యాపారో ధాత్వర్థః ఇతి నాగేశోపాధ్యాయస్య పంక్తయః. ఇదానీం ఏతాసాం పంక్తీనాం అర్థం పరిశీలయామः. అయం నాగేశోపాధ్యాయ గ్రంథः ఏతావత్పర్యంతం ప్రస్తుతः యः సూక్ష్మతయా విలోకనే సతి జగదీశతర్కాలంకారాణం గ్రంథస్య నిరాకరణపరః అయం నాగేశోపాధ్యాయ గ్రంథः ఇది. అతః ఆదౌ అత్ర కిం కర్తవ్యం ఇత్యుక్తే జగదీశోపాధ్యాయ ప్రణీత శబ్దశక్తి ప్రకాశికా కించిత్ విలోకనీయ. తేన తర్కాలంకారాణం జగదీశాచార్యాణం మతం కిం వర్తతే ఇది జ్ఞాయతే. తదనంతరం తస్య మతస్య విషయే ఏతే కథమభిప్రయంతి నాగేశోపాధ్యాయాः ఇది జ్ఞాతుం సుకరం. తే మహానుభావాः జగదీశతర్కాలంకారాः శబ్దశక్తిప్రకాశికాయాం ఏవం అభిప్రయంతి యథా రణాత్ పరాజయతే ఇత్యత్ర యుద్ధ నివృత్తి పరాజేః అర్థః పంచమ్యాస్తు ద్వేషః తేన రణగోచర ద్వేషజన్య యుద్ధ నివృత్తిమాన్ దేవదత్తః ఇది బోధః ఇది తర్కాలంకారాణం గ్రంథः ఏవం రీత్యా వర్తతే. తేషాం అభిప్రాయः కథం వర్తతే ఇత్యుక్తే రణాత్ పరాజయతే ఇత్యుదాహరణం స్వీకృతం. అత్ర పరా ఉపసర్గపూర్వక జిధాతోః యుద్ధ నివృత్తిః ఇత్యర్థः. రణాత్ ఇత్యత్ర యా పంచమీ శ్రూయతే పంచమ్యాः ద్వేషः ఇత్యర్థः. నైయాయికానాం మతే
प्रथमान्तार्थमुख्यविशेषकबोधः स्वीक्रियते इति हेतोः रणगोचरद्वेषजन्ययुद्धनिवृत्तिमान् देवदत्तः इत्येवं बोधः भवति इति ते जगदीशतर्कालङ्काराः अभिप्रयन्ति। तदनन्तरम् अनया रीत्या जगदीशतर्कालङ्कारैः तस्मिन् ग्रन्थे प्रोक्तं। ततः तैरेव उक्तं कृत्यसाध्यत्वधीप्रयुक्तप्रवृत्त्यभाववत्वं तत्र पराजयेरर्थः। पंचम्यास्तु विशेष्यत्वं तच्च धात्वर्थैकदेशे बुद्धौ अन्वितं तेन रणधार्मिक स्वकृत्यसाध्यत्वधीप्रयुक्तप्रवृत्त्यभाववान् देवदत्तः इत्याकारकः तत्र बोधः इत्यपि वदन्ति इति तैः उक्तम्। एतावता किं जातं, जगदीशतर्कालङ्कारैः अत्र मतद्वयं प्रदर्शितं। द्वितीयमिदं मतम्, इदं नागेशोपाध्यायस्य अनुकूलं वर्तते। कथम् इति द्रक्ष्यामः। पक्षद्वयं तैः प्रतिपादितम् इत्युक्तं। तत्र प्रथमः पक्षः न युक्तः, तेन वाक्येन तादृशबोध अननुभवात् नागेशोपाध्यायाः अभिप्रयन्ति। यद्यपि जगदीशतर्कालङ्कारैः रणात् पराजयते इत्यत्र पक्षद्वयमुक्तं, तयोः द्वयोः पक्षयोः मध्ये प्रथमः पक्षः न युक्तः। कुतः इत्युक्ते तेन वाक्येन नाम तस्य पक्षस्य आश्रयणे यः अर्थः तादृशबोध अननुभवात्। ततः प्रवृत्त्यभावस्यैव आनुभाविकत्वाच्च। तस्माद्वाक्यात् प्रवृत्त्यभावः इत्यर्थ एव अनुभवसिद्धः भवति, न तु तदुक्तरीत्या अर्थः इति। किञ्च अध्ययनात् पराजयते इत्यत्र अनुपपत्तेश्च सः बोधः तत्र नायाति। अतः द्वितीयः कल्पः यः उक्तः अर्थात् द्वितीयः पक्षः यः प्रोक्तः कृत्यसाध्यत्वधीसमानाधिकरणः इति सः पक्षः युज्यते इति प्रस्तुतम्। अध्ययनं न मत्कृतिसाध्यम् इति ज्ञानसमानाधिकरणम् इत्यर्थः। नाम पंक्तिः कथं वर्तते, कृत्यसाध्यत्वधीसमानाधिकरणः इति। अत्र कृतिः नाम प्रकृति अध्ययनात् पराजयते इत्यादिषु वाक्येषु अध्ययनरूपा कृतिः। कृत्यसाध्यत्व नाम अध्ययनं मत्कृतिसाध्यं नास्ति इति यद् ज्ञानं तद् ज्ञानसमानाधिकरणम् इत्येवं रीत्या अर्थः भवति। तत्र शब्दशक्तिप्रकाशिकायाः व्याख्यातारः कृष्णकान्ताचार्याः एवमाहुः। रणे प्रवृत्तिनिवृत्त्योः असत्त्वदशायामपि तत्प्रयोगापत्तिः इति अस्वरसः वदन्ति इत्यनेन सूचितः इति। इदं न युज्यते। नागेशोपाध्याय वदन्ति, भोः तर्कालङ्कारैः अत्र पक्षद्वयं प्रदर्शितं, तत्र प्रथमपक्षः न युज्यते इत्यस्माभिः प्रोक्तं। भवद्भिः किमुच्यते नाम कृष्णकान्ताचार्यैः किमुच्यते, द्वितीयस्मिन् कल्पे वदन्ति इत्युक्तम्, अतः अत्र अस्वारस्यं प्रकटीकृतं जगदीशतर्कालङ्कारैः इति कृष्णकान्तटीकाचार्याः वदन्ति। इदं न युज्यते। कुतः? प्रागुक्तरीत्या तद्दशायामपि तत्प्रयोगस्य इष्टत्वात्। अतः अत्र जागृत्या पश्यन्तु, मूलं नागेशस्य अनुकूलतया वर्तते, किन्तु तस्य मूलस्य व्याख्यानं यद्वर्तते कृष्णकान्तटीका इति तत्तु नानुकूलम् इति नागेशाशय भवति।
తదనంతరం విషమస్థల టిప్పణీ ఇది కాచన టిప్పణీ తత్రైవ అస్తి. తైః ఏవం తత్ర లిఖితం టిప్పణీకారైః శ్రీకృష్ణాత్ పరాజయతే శిశుపాలః అధ్యయనాత్ పరాజయతే బాలః ఇత్యాదౌ ధాతోః అసహిష్ణుతా పంచమ్యాః కర్మత్వం ఆఖ్యాతస్య ఆశ్రయత్వం అర్థః. శ్రీకృష్ణం న సహతే ఇతి తదర్థ వివరణాత్. అసహిష్ణుతా చ ద్వేషః అభిభవ అశక్య జ్ఞానత్వం వా. ఇత్థం చ శ్రీకృష్ణ విషయక ద్వేషవాన్ శ్రీకృష్ణ విషయక అభిభవ అశక్య జ్ఞానవాన్ వా ఇత్యాది తత్ర బోధః ఇది భవానందవాగీశాః వదంతి ఇది విషమస్థల టిప్పణీకారైః ఉక్తం. పూర్వోక్త ఉదాహరణే తదుక్త బోధః న అనుభవే అస్తి ఇది నాగేశోపాధ్యాయ వదతి. నామ విషమస్థల టిప్పణీకారస్య మతం అత్ర నిరాక్రియతే. పరాజయరసోఢః ఇది సూత్రసత్వేన పంచమ్యాః కర్మాత్వార్థకత్వం నైవ ఘటతే. తత్ర పూర్వం నామ విషమస్థల టిప్పణీకారైః పంచమీ విభక్తేః కర్మత్వమర్థः ఇతి. కింటు యావతా పరాజయరసోఢ ఇది సూత్రస్య తత్ర ఉత్థితిः వర్తతే తదానీం అపాదానత్వం ఇత్యేవ తత్ర అర్థः వక్తవ్యः. కర్మత్వార్థకత్వం నైవ ఘటతే. తద్వాక్యాత్ గ్లాయతి ఇత్యర్థ ఏవ ప్రతీయతే నతు తదుక్తః అర్థः. కర్మత్వబోధకత్వే ద్వితీయా విభక్తిరేవ నతు పంచమి. కించ విషమస్థల టిప్పణీకారైః కిముక్తం అత్ర కర్మత్వం బోధ్యతే. यदि कर्मत्वं बोध्यते चेत् कर्मणि द्वितीय सूत्रेण द्वितीया विभक्तिरेव स्यात्. किन्तु अत्र श्रूयते पञ्चमी अर्थस्तु कर्मत्वरूपः अर्थः इति वक्तुं न शक्यते इति. एते अंशाः वस्तुतः लघुमञ्जूषायां नागेशोपाध्यायैः कण्ठतः नोक्ताः. किन्तु तस्य वैयाकरणसिद्धान्तलघुमञ्जूषा ग्रन्थस्य सुबर्थ विचारस्य यद्व्याख्यानं वर्तते अस्मद्गुरुचरणैः स्वनामधन्यैः विरचिता व्याख्या यद् वर्तते तत्र एते सर्वेप्यंशाः सुष्ठु वर्णिताः. एवं स्थिते अत्र पदवाक्यरत्नाकरे एवं रीत्या गोकुलनाथाचार्यैः एवं रीत्या उक्तं. द्वेषाधीना निवृत्तिः पराजयेरर्थः. पंचम्यर्थ विषयता तु द्वेष निवृत्त्योरुभयोरप्यन्वेति. रणद्वेषायत्त रणनिवृत्तिमान् इति बोधः इति पदवाक्यरत्नाकरे उक्तं. तदपि न. तद्वाक्यात् द्वेष अननुभवात् तद्रीत्या धातुः सकर्मकः. अतः प्रकृत सूत्रोदाहरणत्वं न घटते एव. अनया रीत्या नागेश भाव प्रकाशः इति नाम्ना यद्व्याख्यानं वर्तते अस्मिन् व्याख्याने विषमस्थल टिप्पणीकाराणां मतं निराकृतम्. एवं गोकर्णनाथोपाध्यायस्य मतं निराकृतम्. एवमेव कृष्णकांत टीकाकाराः ये सन्ति तेषामपि मतं निराकृतम् इति नागेश भावप्रकाशस्य अध्ययनेन सुस्पष्टमिदं ज्ञायते. एवं स्थिते इदानीं लघुमञ्जूषाकाराणां याः पङ्क्तयः सन्ति तासां पङ्क्तीनाम् अर्थः नाम समन्वयः क्रियते. अभिभावः इत्युक्ते न्यूनीकरणं न्यूनीभवनं च अर्थद्वयं वर्तते. न्यूनीकरणं न्यूनीभवनं च. आद्ये नाम न्यूनीकरणमित्यर्थे धातुः सकर्मकः. द्वितीये अर्थात् न्यूनीभवनमित्यर्थे धातुः अकर्मकः. असोढः इत्युक्त्या द्वितीयः एव अत्र अर्थः ग्राह्यः. सकर्मकस्तु प्रत्युदाहरणे यथा शत्रून् पराजयते. अध्ययनापादानकः देवदत्तकर्तृकः उत्साहभावः इत्येवं रीत्या वैयाकरणानां मते
शाब्दबोधः भवति अध्ययनात् पराजयते इत्यत्र। अध्ययन अपादानकः देवदत्तकर्तृकः उत्साहभावः इति बोधः। एवं स्थिते इदं सूत्रं भगवता भाष्यकृता प्रत्याख्यातं। तत्र महाभाष्ये पंक्तयः एवं रीत्या सन्ति। अयमपि योगः शक्यो अकर्तुं कथम् अध्ययनात् पराजयते इति। य एष मनुष्यः प्रेक्षापूर्वकारी भवति स पश्यति दुःखमध्ययनं दुर्धरञ्च गुरवश्च दुरुपचाराः इति। सः बुद्ध्या संप्राप्य ततः निवर्तते तत्र ध्रुवमपाये अपादानम् इत्येव सिद्धम् इति भाष्यकाराणां पंक्तयः। नाम पूर्वतनेषु नाम भीत्रार्थानां भयहेतुः इत्यत्रापि एवमेव सूत्रप्रत्याख्यानप्रकारः प्रदर्शितः। य एष मनुष्यः, यः कोऽपि मनुष्यः प्रेक्षापूर्वकारी भवति, बुद्धिपूर्वकम् आलोचनं करोति, स पश्यति न विचारयति। छात्रः इति चिन्तयामः। किं विचारयति? दुःखम् अध्ययनम्। अध्ययनम् इत्युक्ते न कदापि सुखं भवति, सर्वदा दुःखमेव। किञ्च दुर्धरञ्च गुरुचरणाः यद्यपि उपदिशन्ति किन्तु तैः यदुपदिष्टं तद् बुद्धौ धारयितुं न शक्यते। किञ्च गुरवः दुरुपचाराः, नाम तस्य मन्दबुद्धेः अयमाशयः। यावती सेवा अपि क्रियते नाम गुरुचरणाः न सन्तुष्टाः भवन्ति, इतोपि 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 सेवां वदन्तः सन्ति इति हेतोः बुद्ध्या सम्प्राप्य ततो निवर्तते। एतावत् किं जातम्? अत्र पूर्वोक्तया रीत्या बुद्धिपूर्वकः संयोगः, बुद्धिपूर्वकः वियोगः, तथा च वृक्षात् पर्णं पतति इत्यत्र यथा वास्तवे विभागे अपादानसंज्ञा भवति वृक्षस्य, एवमेव अत्रापि अध्ययनस्य बुद्धिपूर्वक अपादानत्वं स्वीकृत्य इदं सूत्रं प्रत्याख्यातम्। एतत् सर्वं मनसि निधाय नागेशोपाध्यायेन उक्तं तत्पूर्विका निवृत्तिः, नाम एतादृश बुद्धिपूर्वका निवृत्तिः इत्युक्तम्। तदनन्तरम् अत्र खण्डदेवाचार्यः भाट्टरहस्यम् इति मीमांसकानां ग्रन्थः। तस्य ग्रन्थस्य प्रणेता भवति खण्डदेवाचार्यः इति। तैः एवं रीत्या लिखितं तत्र भाट्टरहस्ये पराजेरसोढः इति सूत्रात् पराजेः धातोः योगे असह्यः अर्थः अपादानसंज्ञः स्यात् इत्यर्थकात् अध्ययनात् पराजयते इत्यत्र पंचमी। अत्र धात्वर्थः अनिष्टं, पंचम्यर्थः जन्यत्वम्, अध्ययनजन्य अनिष्टाश्रयत्वम् इति शाब्दबोधः इति खण्डदेवाचार्याः अभिप्रयन्ति। इदानीं नागेशोपाध्यायरीत्या खण्डदेवाशयस्य समन्वयः क्रियते। आद्ये अनिष्टं धात्वर्थः, अध्ययनजन्यम् अनिष्टम् इति बोधः इति तु न युक्तं, तथा बोध अननुभवात्। असोढशब्देन तदर्थालाभाच्च प्रेक्षापूर्वकारी मनुष्यः अध्ययनस्य दुःखत्वदुर्धरत्वादि पर्यालोच्य बुद्ध्या प्राप्य ततो निवर्तते इति भाष्येण सर्वथा अध्ययन अप्रवृत्तावपि अस्य प्रयोगस्य इष्टतया तत्र अनिष्टस्य अध्ययनजन्यत्व असंभवाच्च इति नागेशोपाध्याये तत्र लिखन्ति। इदानीं नागेशोपाध्यायस्य आशयः एवं रीत्या अस्ति इति विवर्यते। आद्ये नाम अकर्मकधातुघटिते वाक्ये, नाम अध्ययनात् पराजयते इति वाक्ये अध्ययनजन्यम् अनिष्टम् इति बोधः इति तु नाम इति खण्डदेवाचार्योक्तं यत् तत्तु न युक्तं। कुतः? वैयाकरणमते तथा बोधस्य अननुभवात्। मीमांसकाः वदन्तु नाम अध्ययनजन्यम् अनिष्टम् इति, किन्तु
वैयाकरणां मते तादृश अनुभवः नास्ति। कुतः? सूत्रे असोढः इति शब्दः वर्तते। तेन शब्देन अयमर्थः न लभ्यते एव। असोढः नाम असह्यः इत्येव अर्थः लभ्यते, न तु अनिष्टम् इति। भवतु लक्षणया अयमर्थः लभ्यते इत्युक्ते लक्षणया अयमर्थः न वक्तव्यः। अतः कदापि अध्ययने अप्रवृत्ते चैत्रादावपि, नाम अध्ययनस्य आरम्भः न जातः, अयं प्रयोगः इष्ट एव इति खण्डदेव दिश अयं प्रयोगः न स्यात्। वस्तुतस्तु खण्डदेवाशयः वैयाकरणानाम् अनुकूल एव। कुतः? अरे इतः पूर्वमुक्तं किल भवद्भिः खण्डदेवाशयः वैयाकरणान् नानुकूलः इति चेत् अत्र जागृतया श्रोतव्यं, परिशीलनीयम्। अनिष्टं धात्वर्थः इत्यत्र खण्डदेवस्य नैर्भर्यं नास्ति। नाम अनिष्टं धात्वर्थः इत्येव अङ्गीकर्तव्यम् इत्यत्र नैर्भर्यं नास्ति। अत एव अग्रे उक्तं खण्डदेवाचार्यैः केचित्तु असहनं धात्वर्थः अध्ययनं न सहते इति विवरणात् इत्याहुः इत्यपि तैः उक्तम्। अत्र केचित्तु इति यदुक्तं तदेव तेषां सिद्धान्तत्वेन स्वीकर्तव्यम्। अस्मिन् सिद्धान्ते पञ्चम्यर्थः विषयत्वम्, अध्ययनविषयकसहनाभावाश्रयत्वं, चैत्रीयम् इति बोधः। केचित्तु इति कल्पे एव खण्डदेवस्य तात्पर्यं वर्तते इत्यपि अत्र वक्तुं शक्यते। अनया रीत्या अस्मिन् पाठे एतावता एते अंशाः अस्माभिः विचारिताः सन्ति। आदौ प्रस्तावनायाम् अतीतपाठस्य विषये किञ्चिदेव स्मरणं, तदनन्तरं प्रकृतसूत्रसम्बद्धः उपोद्घातः, ततः परं पराजयरसोढहितसूत्रस्य प्रकृतसूत्रस्य लघुव्याख्यानं, तत्र शब्दशक्तिप्रकाशिकाकाराणां मतनिराकरणं, कृष्णकान्तटीकायाः विषमस्थलटिप्पण्याश्च प्रदर्शनं, नागेशभावप्रकाशदिशा तन्मतनिराकरणं, सूत्रप्रत्याख्यानप्रकारः, खण्डदेवग्रन्थस्य आनुकूल्यम् इत्येवमाद्याः अंशाः अस्मिन् पाठे विस्तरेण विचारिताः इति शम्।